उच्यते अस्मिन् विषये वाक्यपदीये भर्तृहरिणा पदेन वर्णा विद्यन्ते वर्णेषु अवयवान् वा वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन। पदे पश्यामः वयं यत् वर्णाः भवन्ति। एकस्मिन् पदे बहवो वर्णाः तावत् भवन्ति। तत्र वर्णानां संयोजनम् आनुषङ्गिकरीत्या यत् दृश्यते तेषां वर्णानाम् आनुपूर्विकरूपेण समायोजनं तु स्वतः स्वयमेव तावत् तिष्ठति। तदर्थम् उच्यते नागेशेन यत् शास्त्रप्रक्रिया निर्वाहको वर्णस्फोटः। अर्थात जनानां धारणा वर्तते यत् पदे वर्णानां सन्निवेशः, वाक्ये पदानां सन्निवेशः, परन्तु इयं तु एकं प्रकल्पनं वर्तते। चिन्तनमिदं शास्त्रेण पदस्य यः शक्यार्थः तं स्वीकृत्य वाक्यस्य अर्थाः जनैः क्रियन्ते। शास्त्रेण तावत् नियमस्य समायोजनं भवति, नियमानां समायोजनं भवति। सहजरूपेण यथा बोधगम्यः भवेत् तम् अभिलक्षीकृत्य उच्यते मंजूषायां यत् प्रकृतिप्रत्ययाः तत्तत् अर्थवाचकाः इति तदर्थः। अर्थात यथा पाठकः पठधातोः नुल् प्रत्यये सति पाठकः, यथा कर्ता क्रीधा डुक्री करणे इति धातुः वर्तते। क्री धातोः त्रिच् प्रत्यये कर्ता इति। क्री धातोः अपि एकः अर्थः, नुल् प्रत्ययस्यापि एकः अर्थः। उभयोः अर्थयोः संज्ञाय विज्ञाय अर्थः जनैः क्रियते यत् अयं कर्तृशब्दः अस्य अर्थस्य वाचकः। प्रकृतिप्रत्ययाः तत्तत् अर्थवाचकाः इति तदर्थः। यथा पश्यामः शास्त्रे यत् उपसर्गाः सन्ति, निपाताः सन्ति, धात्वादीनां विभागाः सन्ति। यावन्तः काल्पनिकाः धात्वादयः दृश्यन्ते अस्माभिः ते सर्वे खलु काल्पनिक रूपेणैव ज्ञायते। स्थानिनः स्थाने
लादयः अपि कल्पितः एव तावत् दृश्यते। तदर्थं स्थानिनः लादयः आदेशाः तिवादयः कल्पिता एव। तत्र ऋषिभिः स्थानिनां कल्पिता अर्थाः कंठरवेणैव उक्ताः। अयम् अभिप्रायः यत् वाक्यानां ज्ञानं समेषां भवति, परन्तु समेषां न भवति इदमपि सत्यम्। दृश्यते जे खलु वैयाकरणाः तेषां वैयाकरणानां ज्योतिषशास्त्रे न्यूनमेव प्रवेशः तिष्ठति। दैवज्ञानाम् अपरस्मिन् शास्त्रे न्यूनमेव प्रवेशः भवति। जे खलु जस्य विषयस्य अध्येता भवन्ति तस्मिन् विषयस्य उपस्थापने एव ते प्रवीणाः भवन्ति, परन्तु ते खलु अकृतप्रवीणाः अन्यस्मिन् शास्त्रे। तस्मात् कारणात् महाभाष्यकारेण भाष्ये उक्तं यत् सामान्य विशेष लक्षणेन जनानां ज्ञानं यथा भवेत् तस्य कृते तु नियमः क्रियते। यत् अनया रीत्या यदि अध्ययनं यदि भवेत्, अध्ययनं यदि जनैः क्रियते, तथा समेषां वाक्यानां बोधो जायते। आदेशानां तत्र निपातानां धात्वर्थादीनां यावन्तः विभागाः सन्ति ते विभागास्तु ऋषिभिः बोधनाय लाघवरूपेण संज्ञापनाय उक्तवन्तः ऋषयः। आदेशानां तु स्थानीय अर्थाभिधान समर्थस्यैव आदेशता इति भाष्यात् ते अर्थः। एवं भाष्यकारः अपि एतादृशी उक्तिः एव तावत् कथ्यते भाष्यकारेण। एवंच स्थानिनां वाचकत्वमादेशानां वा इति विचारो निष्फल एव। स्थले आदेशः भवति, तदर्थं सूत्रमपि वर्तते, स्थानिवदादेशो नलविधौ, अर्थात् स्थानिवत् आदेशो भवति। स्थानिनः जः धर्मः तेन धर्मेण आदेशोपि अन्वितो भवति। एतादृक् यत् प्रकल्पनं तत् प्रकल्पनमपि
निष्फलम एव। कल्पितवाचकत्वस्य उभयत्र सत्वात्, उभयत्र सत्वात् वाचकत्वस्यैव, अर्थात तत्र तु कल्पनया शास्त्रकारेण यत् प्रकल्पितं तं प्रकल्पितं तथ्यम अनुसृत्य अध्येमः वयं, तेन अध्ययेन अस्माकम् अपि अर्थबोधो जायते। मुख्यं वाचकत्वं तु कल्पनया बोधित समुदाय रूपे पदे वाक्ये वा लोकानां तत एव अर्थबोधात्। किंतु वस्तुतः वाक्यानां पदानां यत् वाचकत्वं तु इह लोके एव तावत् सन्ति, किंतु न संभवो वर्तते यत् तेषां वाक्यानां पदानां लौकिकरीत्या ज्ञानकरणं। तदर्थं शास्त्र माध्यमेन तु एका गतिर्भवति, जेन सहजतया तेषां समस्त लौकिक वाक्यानां पदानां ज्ञानं जायते। तदर्थं नागेशेन वाक्यपदीयस्य श्लोकम् उद्धृत्य उच्यते उपेय प्रतिप्रत्यर्थः उपाया अव्यवस्थिता इति। न्यायेन व्याकरण भेदेन स्थानि भेदेपि न क्षति। अर्थात यथा रामेण वर्तते, तो पाणिनि व्याकरणानुसारेण राम शब्दात् टा विभक्तो अर्थात तृतीया एक वचने टा विभक्त टा प्रत्यये टा स्थानिनः स्थाने इनादेशे गुणे सति रामेण णते सति भवति। किंतु अन्यस्मिन् व्याकरणे दृश्यते यत् एन इति प्रत्ययः टा इत्यस्य स्थाने विहितो वर्तते। तत्रापि रामेण रामेण अस्य पदस्य कृते यथा पाणिनिः टा प्रत्ययस्य प्रकल्पनं क्रियते तथैव अन्यस्मिन् व्याकरणे एन प्रत्ययः दृश्यते। किंतु वस्तुतः रामेण एव तावत् सिद्ध्यति। तर्हि नास्ति विसंगतिः। जया पद्धत्या वा भवतु शब्दार्थः एव सहज रूपेण बोधगम्यो यथा भवेत् तस्य कृते एव एषा शास्त्रीय परंपरा वर्तते। देशभेदेन लिपिभेदवत् इति दिक्। यथा वंगीयाः लिखन्ति तत्र तु बंगदेशीय लेखने अक्षराणां यः क्रमः सः क्रमः भिन्नः देवनागरी लिपितः। किंतु उभयोः वाचनं यस्मिन् वा यत्र भवेत् तत्र तु समत्वं दृश्यते एव। तदर्थं यथा लिपिभेदाः भवन्ति तथैव प्रक्रियायाः निर्वाहक
रूपेण प्रकल्पनम अपि भवन्ति प्रकल्पनानि अपि सन्ति नास्त्यत्र तु विसङ्गतिः इति तु अत्र नागेशस्य अभिप्रायः। अनन्तरं प्रमाण विषये चर्चा क्रियते। स्फोटात्मक शब्दानां परिचयः उपस्थाप्य प्रमाण विषये स्वकीयं मतम् इदानीं प्रदर्शयन्ति नागेशः। स्फोटात्मक शब्दानां यः स्वरूपः तस्य स्वरूपस्य परिचयः आवश्यकः आसीत्। शब्दानाम् एव तावत् विवेचनं वैयाकरणैः क्रियते। स शब्दः कीदृशः, ध्वन्यात्मकः अपि स्फोटात्मकः अपि। तार्किकैः उच्यते यत् न शब्दाः नित्याः, अर्थात ते शब्दानाम् अनित्यत्वं प्रकटयन्ति, परन्तु वैयाकरणैः शब्दानां नित्यत्वं स्वीक्रियते। उभयोर्मध्ये मतपार्थक्यं तु वर्तते एव। तदर्थं शब्दानां परिचयः आवश्यकः आसीत्। स्फोटस्य निरूपणम् अग्रिमे प्रकरणे नागेशेन करिष्यते। तत्र तु स्फोट विवेचनं वर्तते। तत्रैव ग्रन्थरीत्या यद् विवेचनं विहितम् अस्ति तस्य विवेचनं करिष्यामि। इदानीं यत् प्रमाण विषये चर्चा क्रियते नागेशेन तं स्वीकृत्य अर्थः प्रस्तौमि। तत्र प्रत्यक्ष अनुमान उपमान शब्दा प्रमाणानि इति गौतमसूत्रे प्रमाण विषये मतभिन्नत्वं दृश्यते। यथा चार्वाकाः आमनन्ति प्रत्यक्षमेव प्रमाणम्। कश्चन प्रत्यक्ष अनुमान द्विविधं प्रमाणं मन्यते। कश्चन प्रत्यक्ष अनुमान उपमान प्रमाणानां स्वीकरोति, परन्तु तार्किकाः प्रत्यक्ष उपमान अनुमान शब्दाः प्रमाणानि इति वदन्ति। गौतमसूत्रे वर्तते प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इति भावः। शब्दश्च कस्तावत् शब्दः तत्शब्दश्च आप्तोपदेशरूपः प्रमाणम्। अर्थात शब्दस्य अर्थः क्रियते आप्तोपदेशरूपः प्रमाणम्। आप्तस्तु यथार्थवक्ता, अर्थात यथ रूपेण शब्दमाध्यमेन जन्निगदितं वर्तते तं शब्दमाध्यमेनैव तावत् ज्ञायते अस्माभिः। तदर्थम् उच्यते यत् शब्दश्च आप्तोपदेशरूपः प्रमाणम्। आप्तः नाम
आप्तस्य विश्लेषणं करोति। आप्तः नाम अनुभवेन वस्तुतत्त्वस्य कार्त्स्येन निश्चयवान्। आप्तः नाम अनुभवेन वस्तुतत्त्वस्य वस्तुतः यत् तत्त्वम् अभिनिहितं वर्तते तं वास्तविकतत्त्वमेव कार्त्स्येन तावत् निश्चयं कुर्वन्ति। रागादिवशात् अपि नान्यथावादी यः स चरके पतंजलि। भगवता पतंजलिना अपि वैद्यकशास्त्रे चरकसंहितायाम् एतादृशः एव तावत् अर्थः कृतः यत् रागादिवशादपि यः तस्य स्वभावः तस्य स्वभावस्यैव वर्णनं करोति। तथा शुश्रूषा एकः शब्दः तस्य शब्दस्य यः अर्थः सः अर्थः एव तावत् विधीयते स तु वास्तविक अर्थः। परन्तु शुश्रूषा अस्य शब्दस्य यदि अन्यः अर्थः भवेत् तर्हि अवास्तविकः। तं स एव तावत् अत्र उच्यते यत् रागादिवशादपि नान्यथावादीयः स चरके इति पतंजलि। अनन्तरम् अस्ति तावत् एकः प्रश्नः। कः प्रश्नः? यत् वाक्येन ज्ञानं भवति तस्य ज्ञानस्य नाम शाब्दबोधः। शाब्दबोधः कया रीत्या भवति? तत्र कः हेतुः? कारणस्य नाम हेतुः भवति न। तर्हि हेतोः इत्यस्य किं लक्षणं? तस्मिन् विषये उच्यते यत् तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्ट ज्ञानम हेतु। तद्धर्मावच्छिन्न विषयक अर्थात स शब्दः तेन धर्मेण अवच्छिन्नः। यदा घटः एकः शब्दः घट धर्मेणैव सह अवच्छिन्नो वर्तते। तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति स खलु स घटः शाब्दबोधं कारयति। शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित अर्थात तेन धर्मेण अवच्छिन्न अजः घट पदार्थः तस्य जः अर्थः अर्थात वृत्ति रूपात्मकः स वृत्ति रूपात्मकः विशिष्टपरकः तादृक् यत् ज्ञानं वा तेन यत् ज्ञानम् उत्पद्यते स एव अत्र हेतुरूपेण विज्ञायते। अतएव न अग्रहीत वृत्तिकस्य शाब्दबोधः न अग्रहीत वृत्तिकस्य शाब्दबोधः अतएव न अग्रहीत नाग्रहीत वृत्तिकस्य शाब्दबोधः अर्थात शाब्द बोधो भवति। शब्दस्य ज धर्म तेन धर्मेण तेन धर्मेण ज अवच्छिन्नः
स एव अवच्छिन्नात्मक अवच्छिन्न तेन अवच्छिन्नेन धर्मेण शाब्द बुद्धित्वा प्रच्छिन्नं प्रति वृत्ति विशिष्ट ज्ञानं कारयति। तर्हि अग्रहीत वृत्तिकस्य अर्थात यथा मधुर शब्दस्य उच्चारणं भवति, घट शब्दस्य वा उच्चारणं यथा इदानीं तावत् उदाहरण रूपेण तावत् प्रस्तुतं, तो घटम एव तावत् स्वीकरोतु, घटमेव स्वीकरणे नास्ति क्षतिः, घटमेव तावत् स्वीक्रियताम्। घट शब्दस्य उच्चारणानन्तरं घटे किं स्थापितं भवति? जलम्। घट इति उच्चारणे सति पिपासायाः शान्तिः भवति वा? न, प्रश्नः एव नागच्छति। यतोहि घट इत्यस्य जलम् अर्थः न वर्तते, घटस्य घटः अर्थः भवति। घटे जलं स्थापितं भवति, तस्य तो धर्मः। तस्यैव तत्र अत्र हेतुरूपेण इदानीम् उल्लेखः कृतः ग्रन्थकारेण। अतएव च उच्यते अस्मिन्नेव प्रसंगे, अतएव च न हि गुड इत्युक्ते मधुरत्वं प्रकारतया गम्यते। यथा गुड शब्दः तस्य उच्चारणे तस्मिन् उच्चारणे तुम किं तु मधुरत्वं मुखे आयाति न। तदर्थं गुड शब्दस्य गुड अर्थः, तस्य च धर्मः, तेन धर्मेण च अवच्छिन्नः स अवच्छिन्नात्मकः शब्दः कं शाब्दबोधं प्रति गच्छति तत्तु अन्यायकारीतिः। तस्यैव अत्र उच्यते यत् न हि गुड इत्युक्ते मधुरत्वं प्रकारतया गम्यते इति समर्थसूत्रभाष्यं संगच्छते। इति तु भाष्ये भगवता अस्य समर्थनं पतञ्जलिना अपि कृतम्। गुडादि शब्देन गुडत्वजाति अवच्छिन्नो गुडपदवाच्येत्येव बोधो जाति प्रकारकः। गुडादि शब्देन गुडादि गुडादीनां शब्दानां गुड भवतु, शर्करा वा भवतु, राम श्याम देवदत्तादि वा भवतु, नास्ति तावत् तत्र तु विसङ्गति। तर्हि गुडादि शब्देन गुडत्वजाति अवच्छिन्नः किं गुडपद एव वाच्यः इत्येव बोधो भवति, न तु भवतु इति तु जाति प्रकारक अर्थः। मधुरत्वं तु गुडो मधुर ऐक्ष्वत्वात्, मधुरत्वं तु किमर्थं दृश्यते? तो गुडो मधुरं मधुरस्य स्वादनम् ऐक्ष्वत्वात्। तत्र तु हेतु वर्तते किम्? इक्षोः गुडं निष्पद्यते, तदर्थम् इति अनुमान रूपमानान्तरं गम्यम्। इति तु उपमानान्तरमेव तावत् गम्यमानं भवति। विशेष्य अत्र उच्यते यत् विशेष्य विशेषण भाव व्यत्यासेन गृहीत शक्तिकस्य पुंसो घटपदात् घटत्व विशिष्ट घटबोधवारणाय तद्धर्मावच्छिन्नेति। अर्थात् तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्म वच्छिन्न वृत्ति विशिष्ट ज्ञानम हेतु तत्र तु तद्धर्मावच्छिन्नं वर्तते। तद्धर्मावच्छिन्न इति कथम्? अनेन किं ज्ञायते?
तत्र विशेष्य विशेषण भाव व्यत्यासेन भवति न। स्थूलः घटः, स्थूलः पुरुषः, स्थूलः तु विशेषणं, पुरुषस्तु विशेष्यः। तो विशेष्य विशेषणयोर्मध्ये यथा व्यत्यासो भवति, तेन व्यत्यासेन अन्यः एकः अर्थः तावत् आगच्छति, सः अर्थः व्यत्यासेन यथा नागच्छेत् तस्य कृते अत्र तु तद्धर्मावच्छिन्न पदस्य प्रयोगः वर्तते। ज्ञाने तु वृत्ति वैशिष्ट्यञ्च स्वविषयक उद्बुद्ध संस्कार समानाधिकरण्यस्य स्वाश्रय पद विषयकत्व उभय संबंधेन बोध्यम्। शब्दो हि येन व्यापारेण स्वीयम् अर्थं बोधयति सा वृत्तिः। शब्दो हि येन व्यापारेण स्वीयम् अर्थं बोधयति सा वृत्तिः। वृत्ति तर्हि ज्ञाने वृत्तिवैशिष्ट्यञ्च शब्दस्य ज्ञानं भवति, तत्र तु वृत्तिरेव कारणं। शब्दस्य उच्चारणं के कस्मिन् व्यापारे केन व्यापारेण युक्तः अयं शब्दः वर्तते। तत्र वृत्तिवैशिष्ट्यञ्च स्वविषयक उद्बुद्ध संस्कार, अर्थात् अस्मिन् अपि अर्थे एषः शब्दः दृश्यते, अयं शब्दो वा दृश्यते। उद्बुद्ध संस्कार समानाधिकरण्यस्य स्वाश्रय पद विषयकत्व उभय संबंधेन बोध्यम्। अतो तदर्थं न गृहीत वृत्तिकस्य बोधो नापि विस्मृतिकस्य नापि तद्वाचक पदम अजानतो नापि घटपदादाश्रयत्वेन उपस्थिताकाशस्य जनकतया उपस्थित चैत्रादेश्य बोधः। तदर्थं घटपदेन न तावत् पटस्य ज्ञानं भवति, घटपदेन घटस्य तावत् बोधो भवति। अर्थात् यस्य शब्दस्य उच्चारणं भवति तेन शब्देन तस्यैव अर्थस्य प्रतीतिः जायते। तत्र तु इदमेव कारणं वर्तते। संस्कारकल्पिका सा वृत्तिः। संस्कारकल्पिका अर्थात् संस्कार माध्यमेनैव सः अर्थः आगच्छति। तो तत्र तु संस्कारकल्पिका रूपेणैव सा वृत्तिः गृह्यते। सा वृत्तिरेव स्मृतिरूपेण शाब्दबुद्धिरेव वेत्ति अन्यदेतत् इति तु अत्र अभिप्रायो वर्तते। अनन्तरं शक्तिविषये तावत् आलोचना वर्तते, शक्तिविषयस्य चर्चा वर्तते। सा चर्चा तु श्वः भविष्यति। धन्यवादः।